अस्तु मान्यः। मङ्गलं कुर्मः। ॐ विश्वानि देवसवितुरितानि परासुव यद्भद्रं तन्न आसुव यस्य ज्ञानदया सिन्धोरगाधस्यानघागुणाः सेव्यतामक्षयो धीराः सश्रिये चामृताय च। नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मान्यः। वयम् अमरकोशः इत्याख्यस्य ग्रन्थस्य प्रथमकाण्डस्य दिग्वर्गं पठन्तः स्मः। तृतीयः वर्गः एषः। तत्र तृतीयः पाठः गतपाठः प्रवृत्तः यत्र इन्द्रादिगजानां नामानि पुष्पदन्तः सार्वभौमः सुप्रतीकश्च दिग्गजाः इमानि पठितानि। ततः ऐरावतादीनां हस्तिनीनां नामानि पठितानि। करिण्यो भ्रमुकपिला पिङ्गलानुपमाः क्रमात् अपि च ताम्रकर्णी शुभ्रदन्ती चाङ्गना चाञ्जनावती एतेषां नाम्नाम् अपि व्युत्पत्तिसहितं विचारः कृतः। इदानीं चतुर्थः पाठः अस्माकं क्रमे आरब्धः भवति। तत्र अग्रे विषयः उच्यते द्वे अग्न्यादिकोणस्य इति। तत्र नाम अग्न्यादिकोणः नाम दिशां मध्यस्थः भागः कश्चन भवति। तस्य नाम द्वयं। यथा एवम् अस्ति खलु पूर्व पश्चिम। अत्र पूर्व पश्चिम उत्तर दक्षिण। तर्हि चतुसॄणां दिशां यः एषः मध्यभागः एषः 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 च एतस्य मध्यभागस्य नाम अस्ति। नाम द्वे नामनि स्तः। एकम् अपदिशम् अपरं च विदिक्। एतद्विषये व्याख्याता किं कथयति तत् पश्यामः। पश्यन्तु। अ- अत्र पश्यन्तु एकक्षणम्। किं कथयति। क्लीबाव्ययं त्वपदिशम्। पश्यन्तु। क्लीब अव्ययम् क्लीबाव्ययम् क्लीबञ्चैतत् अव्ययञ्च क्लीबाव्ययम् नाम एतत् नपुंसकलिङ्गे भवति। किम् अपदिशम् अपि च अव्ययम् भवति। सदृशं त्रिषु लिङ्गेषु सर्वासु च विभक्तिषु वचनेषु च सर्वेषु यन्न व्येति तदव्ययम् इति अव्ययलक्षणमपि अस्माभिः श्रुतं स्यात्। यत् सर्वदा समानरीत्या तिष्ठति परिवर्तनं न भवति इति। कर्मधारयः अव्ययीभावत्वसूचनार्थः इति। नाम क्लीबञ्चैतत् अव्ययञ्च इति यः कर्मधारयः अस्ति सः कर्मधारयः प्रकृते अव्ययीभावसमासः अस्ति एतस्य विषयस्य सूचनाय अस्ति। नाम अपदिशम् इति पदे अव्ययीभावः अस्ति इति सूचनाय अस्ति इति। अव्ययीभावश्च इति सूत्राभ्यां सूत्रद्वयमस्ति। अव्ययीभावश्च पश्यन्तु। प्रथमाध्याये एकं सूत्रमस्ति अव्ययीभावश्च। द्वितीयाध्याये अपरं सूत्रमस्ति अव्ययीभावश्च। तर्हि अनयोः मध्ये एकेन नपुंसकलिङ्गता क्रियते अव्ययीभावस्य अपरेण अव्ययत्वं क्रियते अव्ययीभावसमासस्य। तर्हि उच्यते इति सूत्राभ्यां क्लीबत्वाव्ययत्वयोर्विधानात् नाम अष्टाध्याय्याम् एतद् समानरूपेण दृश्यमानेन सूत्रद्वयेन
अव्ययीभावसमासस्य नपुंसकलिङ्गता किञ्च नाम एतयोः एकेन सूत्रेण नपुंसकलिङ्गता किञ्च एकेन सूत्रेण प्रकृते अव्ययत्वं सम्पाद्यते तेन नाम अतः कारणात् नाव्ययीभावादतोऽन्तो पञ्चम्याः इत्यादि प्रवृत्तिः नाम तत्र व्याकरणे तत्र तत्र अपदिशसु इति स्थिते अव्ययादाप्सुपः इत्यनेन सूत्रेण तत्र सुब्लुक् प्राप्तः भवति परन्तु नाव्ययीभावादतोऽन्तो पञ्चम्याः इत्यनेन सुब्लुक् न भवति अपि तु सुपः अमादेशः भवति यतः अव्ययीभावसमासः अत्र भवति इति अप इति मध्यवाची अप इति अव्ययं यदस्ति अत्र अपदिशम् इति सूत्रे तद् मध्यवाची भवति अस्य विग्रहः कः दिशोर्मध्ये इति विग्रहः अस्य अस्ति तर्हि प्रकृते दिशोर्मध्ये एवमपि सिद्ध्यति दिश दिशोः इत्यत्र कः मूलशब्दः दिश् शकारान्तः शब्दः अतः अव्ययीभावे शरत्प्रभृतिभ्यः इति सूत्रेण टच् प्रत्ययः समासान्तः भवति अतः अपदिश आ मेलनेन अपदिशा विभक्तिकार्ये कृते अपदिशम् इति रूपं सिद्धं भवति आवन्तेन समासे तु नाम दिशा इति तत्र आकारान्तः अपि शब्दः अस्ति भागुरेः आचार्यस्य मते दिश शब्दः यः हलन्तः शकारान्तः सः टाबन्तः अपि अस्ति दिशा इति तथा चेत् दिशयोर्मध्ये इति विग्रहः भवति तस्मिन् पक्षे यदि समासः क्रियते दिशयोर्मध्ये एवं टाबन्तम् आदाय समासः क्रियते तदा तु टच् नापेक्षितः तदा टच् प्रत्ययस्य अपेक्षा तत्र न भवति इति भावः दिशोः इदम् अपदिशम् इतः खण्डनविषयः अस्ति दिशोः इदम् अपदिशं विभक्त्यर्थे अव्ययीभाव इति स्वामी तन्न सम्बन्धमात्रस्य विभक्त्यर्थत्वेपि मध्यस्य तदर्थत्वात् एषः खण्डनविषयः त्यज्यते अपरः यः विषयः उक्तः उपरि सः विषयः तु व्युत्पत्तिपरकः एव यः च ग्राह्यः इति अपदिशं शब्दस्य विषये उक्तं मन्यः महोदय क्षम्यतां महोदय अत्र आम् अव्ययी भाव समासस्य कृते मूलसूत्रं किम्? अव्ययीभाव अव्ययी भाव आम् भाव इति यः प्रथमं सूत्रमस्ति महोदय न न प्रथमपादे तत्र तन्न तु महोदय अव्ययमिति संज्ञां आम् प्राप्नोति। तत्र तत्सूत्रमस्ति खलु अव्ययं विभक्तिसमीपसम्बुद्धिवृद्ध्यर्थाभावात्यया सम्प्रतिशब्दप्रादुर्भावा प्रादुर्भावपश्चाद्यथानुपूर्वयौगपद्यसम्पत्ति साकल्यान्तवचनेषु अनेन अव्ययीभावसमासः भवति तत्रापि विचारः अस्ति अत्र कौमुद्यां महान् विचारः अस्ति तत्रापि अव्ययं विभक्ति इति सूत्रस्य योगविभागेन समासः भवति यतः तत्र तस्मिन् सूत्रे विभक्त्यादयः ये अर्थाः पठिताः सन्ति तेषु मध्यार्थः नास्ति दिशोर्मध्ये इति अर्थः नास्ति अतः तत्र नाम किमुच्यते योगविभागेन एषः समासः क्रियते इति कौमुद्यां विस्तरेण तत्र उक्तमस्ति महोदय अस्तु महोदय अवगतम्। सम्यक् धन्यवादः अग्रे अस्ति विदिक् विदिक् शब्दः अपि अस्मिन् अर्थे एव भवति तत्र किं कथयति दिग्भ्यां विनिर्गता एतत्तु स्त्रीलिङ्गे भवति नाम दिशोर्मध्यभागः विदिक् इति यः उच्यमानः अस्ति सः स्त्रीलिङ्गे भवति दिग्भ्यां विनिर्गता या सा विदिक् भवति तर्हि विपूर्वकात् दिश धातोः अत्र
क्विप् मन्तव्यः, क्विप् प्रत्ययः करणीयः, एतेन न उक्तः अस्ति, परन्तु स्वयं चिन्तनीयम्। तर्हि वि दिश क्विप्, क्विपः सर्वलोपः, ततः विभक्तिकार्ये कृते विदिक् इति रूपं सिद्धं भवति। सैव प्रदिक्, न सैव प्र इति पूर्वकतया अपि पाठः दृश्यते, प्रदिक्। यथा दिशि इत्यस्य दिक् इति प्रथमविभक्तेः एकवचने भवति विभक्तिकार्यं कृत्वा, तद्वत् विपूर्वक दिक् दिश् इत्यस्यापि विदिक् इति सिद्ध्यति, स्त्रीलिङ्गे तद् भवति। प्रत्ययः अत्र क्विप् करणीयः, सर्वलोपः, यथा दिश् इति धातुः अस्ति खलु, सर्वलोपि प्रत्ययः करणीयः कश्चन, क्विप् एव युज्यते इति चिन्तयामि, एतेन उल्लेखः न कृतः अस्ति। यान्यासामन्तरादि आचार्य, सामन्तरालानि आम्। अत्र विधिक् शान्ता इति उक्तं। तत्र शान्ता इति युक्ते को अर्थः? विशेषणम् अस्ति विदिक् इत्यस्य नाम, कदाचित् शान्ता इति नामान्तरमपि स्यात्। नाम स्त्रीत्वस्फोरणाय विदिक् शब्दः स्त्रियाम् अस्ति, अथवा शान्ता इति नामान्तरमपि भवितुमर्हति, यतोहि अ, वस्तुतः विदिक् शान्ता इति कस्यचित् अन्यस्य, हा, एकः ग्रन्थः अस्ति अमरमाला, अत्र पश्यन्तु, इत्यमरमाला, काचित् व्याख्या स्यात्, तत्र एवम् उक्तमस्ति विदिक् शान्ता सैव प्रदिक्। न न, अमरमाला इत्यस्य सम्बन्धः तु इतः आरभ्य अस्ति, कुतः आरभ्य, यान्यासामन्तरालानि प्रदिशो विदिश्यताः इति अमरमाला, अमरमालायाम् एवं रीत्या तत्र दिशां यानि आसाम् अन्तरालानि, नाम आसां यानि आसां, नाम एतासां दिशाम् अन्तरालानि यानि वर्तन्ते तानि प्रदिशः अथवा विदिशः इति उच्यन्ते, नाम प्रदिश इति शब्दः अपि अस्ति। शान्ता इति यदस्ति तत् प्रायः अस्य नामान्तरेण एव प्रयुक्तं स्यात् इति चिन्तयामि, अथवा या विदिक् भवति सा शान्ता भवति। तत्र शान्ता इदानीम् अस्य तु बहवः अर्थाः भवन्ति, नाम शब्दरहिताः, कोलाहलरहिताः अथवा क्रियारहिताः, एतादृशाः अर्थाः तत्र स्वीकरणीयाः, तैः अर्थैः अत्र निर्वाहः करणीयः इति चिन्तयामि महोदय। अस्तु महोदय, आचार्य, विदिक् धन्यवादः। इति गतिसमासः वा? आम्, अस्तु। गतिसमासः वक्तुं शक्यते। महोदय, विनिर्गता इति अर्थ को, आह, विनिर्गता इति कः अर्थः? कुत्र उक्तमस्ति? अत्र प्रथमं पंक्ति में महोदय, दिग्भ्यां। विनिर्गता, दिग्भ्यां विनिर्गता, दिशाओं से जो निकल गई है, दिशाओं में नहीं है, यथा अत्र पश्यतु, एवमस्ति खलु, उत्तर दिक् पूर्व दिक्, उत्तर दिक् एषा पूर्व दिक्, तर्हि वस्तुतः प्रसिद्ध प्रसिद्धाः दिशः तु इमाः चतस्रः, पूर्व पश्चिम उत्तर दक्षिण, आभ्याम् एताः निर्गताः सन्ति, दिशाओं से निकल गई हैं, दिशाओं से बाहर हैं ये, ना तो पूर्व ही है और ना ही दक्षिण ही है, न तो अस्तु, दक्षिणाय अस्ति न च पश्चिमाय अस्ति, न तो उत्तराय न तो पूर्वाय अस्ति न च दक्षिणाय अस्ति, एवं रीत्या समन्वयनं करणीयमिति चिन्तयामि। अस्तु, धन्यवादः। द्वे अग्न्यादिकोणस्य नामनि पठिते अस्माभिः, पठिता, पठितं पठिते पठितानि, पठिते। इदानीम् अग्रे किमस्ति पश्यामः। आ, द्वे मध्यमात्रस्य नामानि, मध्ये तावदेव, दिशोः एव मध्यभागः न, यस्य कस्यापि मध्यभागः यः अस्ति तस्य कृते नामद्वयमस्ति, अभ्यन्तरं त्वन्तरालम् इति। हम्म।
तर्हि तत्र कथयति अभ्यन्तरम् इत्यस्य विग्रहं कथयति अभिगतम् अन्तरम् इति विग्रहः क्रियते। तर्हि अभिगतम् अन्तरम् इत्यत्र उत्तरपदलोपः अपि अनुभूयते अथवा अभिगतार्थे अभिशब्दः प्रयुक्तः अस्ति। तद् अभ्यन्तरम् इत्युच्यते। अन्तरशब्दस्य च बहवः अर्थाः भवन्ति। अन्तरशब्दस्य वस्तुतः व्यवधानम् इत्यपि अर्थः भवति। नाम कयोश्चित् द्वयोः पदार्थयोः मध्ये येन स्थलविशेषेण अन्तरम् अर्थात् व्यवधानं कृतम् अस्ति सः स्थलविशेषः मध्यस्थः अभ्यन्तरपदवाच्यः इति भावः। हम्म, एवम् अभिगतम् अन्तरम् इत्यत्र अपि प्रादिसमासः वक्तुं शक्यः गतिसमासः वा यतः तत्र प्रादिभ्यो वाच्यो वाचोत्तरपदलोपः इत्यादीनि वार्तिकानि सन्ति खलु कुगतिप्रादयः इत्यत्र तत्र अपि च उपरि महोदय पृष्टवती विदिक् इत्यत्र गतिसमासः अत्र वयं वि उपसर्गपूर्वकात् दिश धातोः क्विपुं यदि कुर्मः तर्हि तु उपपदसमासः ग्राह्यः अथवा विनिर्गता इति विग्रहः कृतः खलु विनिर्गता दिग्भ्यां विनिर्गता इत्यर्थे इत्यर्थः स्वीकृतश्चेत् तर्हि तु उपपदसमासः ग्राह्यः। यदि दिक्शब्दः पृथक्तया निर्मितः तस्य तत्र वि अपि च दिक् इत्यनयोः पृथक्तया समासः यदि करणीयः तदा तु गतिसमासः इति वक्तुं शक्यते। द्विधापि विवक्षया समासः सः सिद्ध्यति साधयितुं शक्यते। अस्तु अभ्यन्तरम् द्वितीयं नाम अस्ति अत्र अन्तरालम् अभ्यन्तरं तु अन्तरालं तु इति पादपूर्त्यर्थमपि प्रयुज्यते अवधारणार्थे अपि प्रयुज्यते। तर्हि अन्तरं लाति अन्तरं नाम तदेव अन्तरशब्दस्य व्यवधानादिः अर्थः कश्चन युक्तियुक्तः ग्राह्यः। तर्हि अत्र अन्तर इति उपपदे आतोऽनुपसर्गे कः इत्यनेन ला आदाने इति धातोः कप्रत्ययः क्रियते। अन्तर ला क इत्यस्य अवशिष्यते आतुलोपीठि च इत्यनेन ला इत्यस्य आकारस्य लोपः भवति अन्तर ल ततः अन्तर इत्यत्र रेफोत्तरवर्ती यः पकारः अस्ति तस्य अन्येषामपि दृश्यते इति एतेन सूत्रेण दीर्घः अन्तराल अन्तराल विभक्तिकारे कृते अन्तरालम् इति रूपं सिद्ध्यति मध्ये इत्यर्थे तावत् मध्य इति शब्दः यदा प्रयुक्तः तदा स्पष्टमेव अस्ति यत् द्वयोः पदार्थयोः मध्ये तथा बहूनां पदार्थानां मध्ये कश्चन व्यवहितभागविशेषः आङ् प्रश्लेषो वा नाम अन्येभ्योऽपि इति सूत्रेण अन्तरशब्दस्य रेफोत्तरवर्तिनः अकारस्य दीर्घः अथवा प्रकृते ला धातोः पूर्वम् आङ् इति उपसर्गः अपि स्वीकर्तुं शक्यः तेन अन्तर आ इति सवर्णदीर्घेणापि अन्तरालम् इत्यत्र रा इत्यत्र आकारस्य श्रवणं भविष्यति। मूलविभुजादित्वात् कः नाम यदि आङ् उपसर्गः स्वीकरणीयः तदा आतोऽनुपसर्गे कः इत्यनेन कः प्रत्ययः न शक्यते तदत्र अनुपसर्गे इत्युक्तम् उपसर्गः नापेक्षितः। यदि उपसर्गः स्वीकृतः तर्हि मूलविभुजादित्वात् वार्तिकमस्ति
मूलविभुजादिभ्यश्च अथवा मूलविभुजादिभ्यः कः अनेन वार्तिकेन कप्रत्ययः भवति। तदा अपि अन्तरालशब्दः साधयितुं शक्यते इति भावः। स्पष्टं मान्यः? स्पष्ट महोदय। अभिगतम इत्युक्ते को अर्थः? केवल अभिगतम। तस्य भिन्नार्थः नाम तत्र अस्ति अन्तरम्। अभिगतम् अन्तरं नाम तत्र अन्तरं प्राप्तम् अस्ति यत् तत् अन्तरं नाम व्यवधानम् इति चिन्तयामि। यथा एषः एकः पदार्थः, एषः एकः पदार्थः इति चिन्तयामि। अनयोः द्वयोः पदार्थयोः मध्ये अन्तरम् अभिगतम् अस्ति यत् तत् तत् सः स्थलविशेषः अत्र अभ्यन्तरपदवाच्यः इति भावः। नाम मध्ये यद् विद्यमानं तद् अभ्यन्तरम् अभिगतम् अस्ति अन्तरम् इति। अस्तु महोदय। अत्र अन्तरम् इति अकारान्त शब्द वर्तते। आमामामाम् अस्तु एकं महोदय। यः तत्तु रेफान्त अव्ययम्, तत्तु अव्ययम् अन्तः। तस्य अर्थ समान। हा, तस्य अर्थः अन्तः नाम बहिः इति यः अर्थः तस्य विपरीतार्थे अन्तः इति स्वीक्रियते। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् इत्यादयः श्लोकाः श्रूयन्ते खलु। अस्तु अस्तु, धन्यवादः महोदय नमस्कारः महोदय। नमो नमो मान्यः। तत्र आभ्यन्तरम् इति नपुंसकलिङ्गे अस्ति वा? अभ्यन्तरं नपुंसकलिङ्गे। अन्तरालम् इति अव्ययमस्ति वा? अन्तरालमपि नपुंसकलिङ्गे अस्ति। अस्तु। एकं वाक्ये अन्तरालम् आभ्यन्तरम् इति मध्ये इति अर्थः उक्तः किल? तत्र भवता तत्र अन्तरालम् उपयुज्य एकं वाक्यं कृपया वदतु महोदय। आम्, यथा एतमेव शब्दं पश्यन्तु भवन्तः। किमपि पश्यन्तु, चक्रवालम् इति पश्यन्तु। च ल अनयोः अन्तरालं क्र वा इत्येतत् अस्ति। अन्तरालम् इति कथं भवति तत्र, यदि नपुंसकलिङ्गे अस्ति इति? तद् मध्यमात्रस्य वाचकं नाम मध्ये अस्ति इत्यर्थः। यथा अन्तराले इति न भवति वा? तदपि अन्तरालम्। भवितुमर्हति, तदपि भवितुमर्हति, तदपि भवितुमर्हति, अस्तु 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 महोदय, धन्यवादः। तदपि महोदय, आभ्यन्तरप्रयत्नः अपि च अभ्यन्तर इति द्वयोः तदेव अर्थः समानः। तद् उभयथा भवितुमर्हति। अभ्यन्तरस्य इदम् आभ्यन्तरम्, अभ्यन्तरशब्दात् अण इत्यादिकं तस्य इदम् इत्यनेन कृत्वा आभ्यन्तरम्। भावार्थे अस्ति वा अभ्यन्तर इति महोदय? न, तद्धितप्रत्ययः तस्येदम् इत्यर्थे वक्तुं शक्यते। अभ्यन्तरस्य इदम् आभ्यन्तरम्। द्वयोः अर्थः समानः वा? किञ्चित् भेदः अस्ति। यथा चक्रवाल इत्यत्र च ल इत्यनयोः मध्ये चक्रवाल इति शब्दे क्र वा इत्येतौ आभ्यन्तरौ स्तः। अस्तु। नाम अभ्यन्तरम् अनयोः अस्ति, नाम मध्यभागः अनयोः अस्ति इत्यर्थः। अभ्यन्तरमेव आभ्यन्तरमपि भवितुमर्हति। तत्र प्रज्ञादिभ्यश्च इत्यनेन स्वार्थे अणप्रत्ययं कृत्वा, नाम अभ्यन्तरशब्दस्य यः अर्थः तस्मिन्नेव अर्थे अणप्रत्ययं कृत्वा अपि आभ्यन्तरशब्दः साधयितुं शक्यते इत्यपि अस्ति। सम्यक्। अस्तु महोदय। अग्रे कथयति
चक्रवालं तु मण्डलम् इति। तत्र मण्डलाकारेण परिणतसमूहस्य तादृशसमूहविशेषः यः एवं मण्डलाकारेण परिवर्तितः अथवा परिणतः अस्ति तस्य कृते चक्रवालम् इत्युच्यते। चक्राकारेण वलते वलसंवरणे नाम चक्राकारेण स्थितिं प्राप्नोति चक्रवालं भवति। अत्र चक्र उपपदे सति चक्रवालमिति साधनीयं खलु। नन्दिग्रहीपचादिभिर्विण्यचः इति वलधातोः अच् प्रत्ययः भवति। चक्र वल अचक्रवल अन्येषामपि दृश्यते इत्यनेन दीर्घः पकारोत्तरवचनः अकारस्य दीर्घः चक्रवाल विभक्तिकार्ये कृते चक्रवालम् यद्वा भावे घञ्वालः नाम तर्हि अच् प्रत्ययेन यदि दीर्घः न लभ्यते तर्हि भावे न व्यापारे क्रियायामेव तत्र घञ् प्रत्ययः वक्तव्यः क्रियार्थे एव। तदा चेत् अतोपधाया इत्यनेन वृद्धिः भविष्यति। एतत् तस्य कृते निमित्तपरकत्वम् अपेक्षितं। चक्रवालः चक्रवाल इति। तथा कथ्यते चक्रमेव वालो यस्य इत्यपि अस्ति। वालः नाम तदेव स्थितिविशेषः पोजिशन्। यद्यपि संवरणे इति अर्थान्तराणि अपि स्युः परन्तु अत्र एवम् अर्थः ग्राह्यः। यथा चक्राकारेण वाडते वाडृ आप्लाव्ये इति अच् चक्रवाडम् इत्यपि अस्ति। डलयोरेकत्वस्मरणात् चक्रवालं डलयोरभेदः इत्यपि शाकटायनादिव्याकरणेषु उक्तम् अस्ति। एवं वाडधातोऽपि चक्रवालशब्दः साधयितुं शक्यते इति भावः। ततः मेदिनीकोशस्य उदाहरणं कथयति चक्रवालो द्रिभेदे स्यात् चक्रभेद नाम चक्रवालः अद्रिभेदे नाम अद्रिः नाम पर्वतः खलु स्यात् चक्रवालं तु मण्डले मण्डलाकृतौ नाम एवं मण्डलाकृतौ अपि चक्रवालशब्दः अस्ति पर्वतार्थे अपि अस्ति। मण्डलशब्दस्य विषये अपि कथयति मण्डयति मणिभूषायाम् इदित्वात् नुम् भवति वृषादित्वात् कलच् उणादिप्रत्ययः एषः कलचः अल अवशिष्यते। मण्ड अल मण्डल अथवा मण्डम् अर्थात् भूषां लाति एवमपि विग्रहः शक्यते। मण्डलं देशबिम्बयोः इति। देशार्थे बिम्बार्थे भुजङ्गभेदे सर्पार्थे परिधौ तदेव परिधिः परिधिविशेषार्थे शुनि शुनकार्थे द्वादशराजके एतद् द्रष्टव्यं द्वादशराजकं किं सङ्घाते नाम समूहे कुष्ठभेदे च कुष्ठरोगविशेषः च अस्ति कश्चन तस्मिन् अर्थे अपि भवति इत्येवं द्वे मण्डलाकारेण परिणतसमूहस्य नामनि स्तः चक्र किं चक्रवालम् अपि च मण्डलम् एवम् अत्र विग्रहः अत्र अनयोः शब्दयोः विषये ज्ञातम्। महोदय अत्र स्थलद्वयेन चक्रकारेण वलते अपि च चक्रकारेण वाडते अत्र उपपदसमासः वर्तते। आम् उपपदसमासः पुनः महोदय भूषा इत्युक्ते को अर्थः। भूषा नाम तदेव भूष धातुः कस्मिन् अर्थे अस्ति भूषणेव अत्र महोदय मण्डम् इत्युक्ते अर्थे। भूषमण्डे वा आम् आम् तत्रैव तस्य अन्ये अग्रे के अर्थाः उक्ताः सन्ति न तत्र धातुपाठे। वेशभूषा तत्तु अस्ति भूषा नाम तदेव डेकोरेशन् अथवा तत् भूषधातोः साक्षात् अर्थं न स्मरामि पश्यामि।
अलङ्कारे सत्यं अलङ्कृतकर्ण अलङ्करणे भूषण अलङ्करणम् अलङ्कारः इत्येव अर्थः तत्र इति अर्थः तत्र ग्राह्यः। अस्तु अत्र महोदय स्वार्थे निच् नो चेत् हेतुमत्ति अर्थे महोदय कुत्र अत्र महोदय मण्डम् अ, इति अग्रे मण्डयति मण्डयति इति मण्डलः उभयतापि शक्यते खलु यतोहि हेतुमण्डले महोदय अयं धातु चुरादिगणीय धातु अस्ति न चुरा तदर्थं तर्हि तु स्वार्थे एव वक्तव्य परन्तु चुरादिगणीभ्यः गणीयेभ्यः धातुभ्यः हेतुमण् अपि भवितुमर्हति तत्र क्लेशः सत्यं नास्ति तद् विवक्षानुसारं निर्वाहः करणीयः सम्यक् मन्ये अप्रथमम् तर्हि उत्तमम् अन्ये केऽपि प्रश्नाः सन्ति वयं महोदय वलः कृषिवलः इत्यत्र तु अ, संवरणे इति नास्ति खलु कृषिवलः कुत्र अस्ति शब्दः पृथक् न तत्र वल् इति संवरणे इति आसीत् परन्तु वल्लसंवरणे कृषिवलः इति हा कृषिवलः कृषिवलः तत्र तु तत्र तु अन्यः प्रत्ययः समूहः इति खलु न न तत्र तु तत् सूत्रमस्ति खलु रजः कृष्यास्ति परिषदो वलच् एकं ओ वलच् प्रत्यय वा अस्तु तत्र रजः प्रायं सम्यक् एव स्मरन् अस्मि पश्यन्तु एकं सूत्रमस्ति रजः कृष्या परिषदो वलच् नाम रजस् कृषि आसुति परिषद् इत्येभ्यः वलच् प्रत्ययः भवति क्रमशः रजस्वला कृषिवला आसुतिवला परिषद्वलः एतानि रूपाणि तत्र सिद्ध्यन्ति सः प्रत्ययभेदः अस्ति अस्तु तर्हि यदि कश्चन प्रश्नः नास्ति तर्हि मङ्गलं कुर्मः अस्तु यस्य ज्ञानदया सिन्धोरगाधस्यानघा गुणाः सेव्यतामक्षयो धीरा सश्रिये चामृताय च एवञ्च दिग्वर्गस्य अस्माकं क्रमे एषः चतुर्थः पाठः सम्पन्नः अग्रिमे पाठे अग्रिमं विषयमादाय पुनः उपस्थिताः भविष्यामः तावता नमः सर्वेभ्यः भवद्भ्यः श्रोतृभ्यः मन्यः नमो नमः धन्यवादः महोदय नमो नमः